శ్రీ గురుభ్యో నమః. శ్రీ సుబ్రహ్మణ్య కరావలంబ స్తోత్రం. దీనిని శ్రీ సుబ్రహ్మణ్య అష్టకం అని కూడా అంటారు. హే స్వామినాథ కరుణాకర దీన బంధో, శ్రీ పార్వతీ సముఖ పంకజ పద్మ బంధో, శ్రీశాదిదేవ గణ పూజిత పాద పద్మ, వల్లీసదేవ మమ దేహి కరావలంబం. దేవాదిదేవసుతదేవ గణాధినాథ, దేవేంద్రవంద్య మృదు పంకజ మంజుపాద, దేవర్షి నారద మునీంద్ర సుగీత కీర్తే, వల్లీసనాద మమ దేహి కరావలంబం. నిత్యాన్నదాన నిరతాఖిల రోగహారిన్, తస్మాత్ ప్రదాన పరిపూరిత భక్త కామ, శ్రుత్యాగమ ప్రణవ వాచ నిజస్వరూప, వల్లీసదేవ మమ దేహి కరావలంబం. క్రౌంచాసురేంద్ర పరిఖండన శక్తిశూల, పాశాది శస్త్ర పరిమండిత దివ్యపాణే, శ్రీకుండలీసధర తుండ శిఖీంద్రవాహ, వల్లీసనాథ మమ దేహి కరావలంబం. దేవాదిదేవరథమండల మధ్యవేద్య, దేవేంద్రపీఠనగరం దృఢచాపహస్తం, శూరం నిహత్య సురకోటిభిరీడ్యమాన, వల్లీసనాథ మమ దేహి కరావలంబం. హీరాదిరత్నమణియుక్త కిరీటహార, కేయూరకుండల సత్కవచాభిరామం, హే వీరతారక జయామర బృందవంద్య, వల్లీసనాథ మమ దేహి కరావలంబం. పంచాక్షరాదిమనుమంత్రిత గాంగతోయైః, పంచామృతైః ప్రముదితేంద్రముఖైర్మునీంద్రైః, పట్టాభిషిక్త హరియుక్త పరాసనాథ, వల్లీసనాథ మమ దేహి కరావలంబం. శ్రీకార్తికేయ కరుణామృత పూర్ణ దృష్ట్యా, కామాదిరోగ కలుషీకృత దుష్టచిత్తం, సిక్త్వా తు మామవ కళాధర కాంతి కాంత్యా, వల్లీసనాథ మమ దేహి కరావలంబం. సుబ్రహ్మణ్యాష్టకం పుణ్యం ఏ పఠంతి ద్విజోత్తమాః, తే సర్వే ముక్తిమాయాంతి సుబ్రహ్మణ్య ప్రసాదితః. సుబ్రహ్మణ్యాష్టకమిదం ప్రాతరుద్ధాయ యః పఠేత్, కోటిజన్మ కృతం పాపం తత్క్షణాదేవ నశ్యతి. ఇతి శ్రీ సుబ్రహ్మణ్యాష్టకం. శ్రీ సుబ్రహ్మణ్య భుజంగం. సదా బాలరూపి విఘ్నాద్రిహంత్రీ, మహాదంతి వక్త్రాపి పంచాస్యమాన్యా, విధీంద్రాదిమృగ్యా గణేశాభిధామే, విధత్తాం శ్రియం కాపి కళ్యాణమూర్తిః. న జానామి శబ్దం న జానామి చార్థం, న జానామి పద్యం న జానామి గద్యం, చిదేకా షడస్యా హృది ద్యోతతే మే, ముఖాన్నిస్సరంతే గిరశ్చాపి చిత్రం. మయూరాధిరూఢం మహావాక్యగూఢం, మనోహారిదేహం మహాచిత్తగేహం, మహీదేవదేవం మహావేదభావం, మహాదేవబాలం భజే లోకపాలం. యదా సన్నిధానం గతా మానవా మే, భవాంభోధిపారం గతాస్తే తదైవ, ఇతి వ్యంజయన్ సింధుతీరే య ఆస్తే, తమీడే పవిత్రం పరాశక్తిపుత్రం. యథాబ్ధేస్తరంగాలయం యాంతి తుంగాస్తథైవాపదః సన్నిధౌ సేవతాం మే. ఇతి వోర్మి పంక్తిర్నృణాం దర్శయంతం, సదా భావయే హృత్సరోజే గుహంతం. గిరౌ మన్నివాసే నరాయేధిరూఢాః,
तथा पर्वते राजते ते धिरूढाः इतीव ब्रुवन् गन्धशैलाधिरूढः स देवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तम् जनार्तिं हरन्तं श्रयो मोगुहन्तम् लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसञ्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशम् सदा भावये कार्तिकेयं सुरेशम् रणध्वंसके मञ्जुलेत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनः षट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमानां क्वणत्किङ्किणी मेखलाशोभमानां लसद्देमपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमानाम् पुलिन्देस्य कन्याघनाभोगतुङ्गस्तनालिङ्गनासक्तकाश्मीररागम् नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागम् विधौ क्लुप्तदण्डान् स्वलीलाधृताण्डान् निरस्ते भसुण्डान् द्विषात्कालदण्डान् हतेन्द्रारिषण्डान् जगत्त्राणसौण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदाः षण्डृगाङ्काय दिस्युः समुद्यन्त एव स्थिताश्चेतमन्तात् सदा पूर्णबिम्बाः कळङ्कैश्च हीनास्तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः सहंसानि चञ्चत्कटाक्षावली भृङ्गसङ्गोज्ज्वलानि सुधास्यन्ति बिम्बाधराणि ससूनो तवालोकये षण्मुखाम्बोरुहाणि विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन्दिषु द्वादशस्वीक्षणेषु विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन्दिषु द्वादशस्वीक्षणेषु मयीषत्कटाक्षः सकृत्पातितश्चेद्भवेत्ते दयाशीलकानामहानिः सुताङ्गोद्भवो मेऽसि जीवेति षड्धा जपन्मन्त्रमीशो मुदा जिघ्रते यान् जगद्भारभृद्यो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिरामश्चलत्कुण्डलश्रीलसद्गण्डभागः कटौ पीतवासः करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनूजः इहायाहि वत्सेति हस्तान् प्रसार्याह्वयत्यादराच्छङ्करे मातुरङ्कात् समुत्पत्यतातं श्रयन्तं कुमारं हराश्लिष्टगात्रं भजे बालमूर्तिम् कुमारेश सूनो गुहस्कन्दसेनापते शक्तिपाणे मयूराधिरूढ पुलिन्दात्मजाकान्तभक्तार्तिहारिन् प्रभो तारकारे सदा रक्ष मां त्वम् प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कपोद्गारिवक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं द्रुतं मे दयालो भवाग्रे गृहत्वम् कृतान्तस्य दूतेषु चण्डेषु कोपाद्दहच्छिन्दिबिन्धीति मां तर्जयत्सु मयूरं समारुह्य माभैरिति त्वं पुरः शक्तिपाणिर्ममायाहि शीघ्रम्
प्रणम्या सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम्। न वक्तुम् क्षमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागव्युपेक्षा। सहस्राण्डभोक्ता त्वया सूरनामा हतस्तारकः सिंहवक्त्रश्च दैत्यः। ममान्तर्हृदि स्थं मनः क्लेशमेकम् न हंसि प्रभो किं करोमि क्वयामि। अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे। भवद्भक्तिरोधं सदा क्लुप्तबाधम् ममाधिं द्रुतं नाशयो मासु तत्त्वम्। अपस्मारकुष्ठक्षयास्य प्रमेह ज्वरोन्मादगुल्मादिरोगा महान्तः। पिशाचाश्च सर्वे भवत्पत्रभूतिम् विलोक्य क्षणात्तारकारे द्रवन्ते। त्रुसिस्कन्दमूर्तिः श्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रम्। करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तुलीना ममाशेषभावाः। मुनीनामुदाहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः। नृणामन्त्यजानामपि स्वार्थदाने गुहाद्देवमन्यं न जाने। कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वा धनारी गृहे ये मदीयाः। यजन्तो नमन्तः स्तुवन्तो भवन्तम् स्मरन्तश्च ते सन्तु सर्वे कुमारा। मृगाः पक्षिणो दंसकाये च दुष्टाः तथा व्याधयो बाधकाये मदङ्गे। भवच्चक्तितीक्ष्णाग्रभिन्ना सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैला। जनित्री पिता च स्वपुत्रापराधम् सहेतेन किं देवसेनाधिनाथा। अहं चाति बालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश। नमः केकिने शक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय। नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनः स्कन्दमूर्ते नमस्ते नमोऽस्तु। जयानन्दभूमं जयापारधामं जयामोघकीर्ते जयानन्दमूर्ते। जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदाने सूनो। भुजङ्गाख्यवृत्तेन क्लुप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य। सपुत्रान् कलत्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्ते नरः सः। इति श्रीमत्शङ्करभगवत्कृतौ श्री सुब्रह्मण्यभुजङ्गम् श्री सुब्रह्मण्य पञ्चरत्नम् षडाननं चन्दनलेपिताङ्गम् महोरसं दिव्यमयूरवाहनम् रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये। जाज्वल्यमानं सुरबृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये। द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसीदधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये। सुरारिघोरावहशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये।
इष्टार्थसिद्धिप्रदमे स पुत्रम् इष्टान्नदम् भूसुरकामधेनुम् गङ्गोद्भवम् सर्वजनानुकूलम् ब्रह्मण्यदेवम् शरणम् प्रपद्ये यः श्लोकपञ्चकमिदम् पठतीह भक्त्या ब्रह्मण्यदेव विनिवेशितमानसः सन् प्राप्नोति भोगमखिलम् भुवि यद्यदिष्टम् अन्ते स गच्छति मुदा गुहसाम्यमेव इति श्रीसुब्रह्मण्यपञ्चरत्नम्। श्रीस्कन्दषट्कम् षण्मुखम् पार्वतीपुत्रम् क्रौञ्चशैलविमर्दनम् देवसेनापतिम् देवम् स्कन्दम् वन्दे शिवात्मजम् तारकासुरहन्तारम् मयूरासनसंस्थितम् शक्तिपाणिम् च देवेशम् स्कन्दम् वन्दे शिवात्मजम् विश्वेश्वरप्रियम् देवम् विश्वेश्वरतनूद्भवम् कामुकम् कामदम् कान्तम् स्कन्दम् वन्दे शिवात्मजम् कुमारम् मुनिशार्दूलमानसानन्दगोचरम् वल्लीकान्तम् जगद्योनिम् स्कन्दम् वन्दे शिवात्मजम् प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरम् भक्तप्रियम् मदोन्मत्तम् स्कन्दम् वन्दे शिवात्मजम् विशाखम् सर्वभूतानाम् स्वामिनम् कृत्तिकासुतम् सदा बलम् जटाधारम् स्कन्दम् वन्दे शिवात्मजम् स्कन्दषष्ठम् स्तोत्रमिदम् यः पठेत् शृणुयान्नरः वाञ्छितान् लभते सद्यश्चान्ते स्कन्दपुरम् व्रजेत् इति श्रीस्कन्दषट्कम्। श्रीसुब्रह्मण्य षोडशनाम स्तोत्रम्। प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्तृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तो दशमस्तारकान्तकः एकादशश्च सेनानी गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडशः शिखिवाहनः षोडशैतानि नामानि यः पठेद्भक्तिसंयुतः बृहस्पतिसमो वाचि ब्रह्मतेजो युतो भवेत् यद्यत् प्रार्थयेमर्त्यः तत्सर्वं लभते ध्रुवम् इति श्रीसुब्रह्मण्य षोडशनाम स्तोत्रम्। श्रीसुब्रह्मण्य अष्टोत्तरशतनामावळि। ॐ स्कन्दाय नमः, ॐ गुहाय नमः, ॐ षण्मुखाय नमः, ॐ फालनेत्रसुताय नमः, ॐ प्रभवे नमः, ॐ पिङ्गळाय नमः, ॐ कृत्तिकासूनवे नमः, ॐ शिखिवाहाय नमः, ॐ द्विषड्भुजाय नमः, ॐ द्विषण्नेत्राय नमः, ॐ शक्तिधराय नमः, ॐ पिशितास्यप्रभञ्जनाय नमः, ॐ तारकासुरसंहारिणे नमः, ॐ रक्षोबलविमर्दनाय नमः, ॐ मत्ताय नमः, ॐ प्रमत्ताय नमः, ॐ उन्मत्ताय नमः, ॐ सुरसैन्यसुरक्षकाय नमः, ॐ देवसेनापतये नमः, ॐ प्राज्ञाय नमः, ॐ कृपाळवे नमः, ॐ भक्तवत्सलाय नमः, ॐ उमासुताय नमः, ॐ शक्तिधराय नमः, ॐ कुमाराय नमः, ॐ क्रौञ्चधारणाय नमः, ॐ सेनान्ये नमः, ॐ अग्निजन्मने नमः, ॐ विशाखाय नमः, ॐ शङ्करात्मजाय नमः, ॐ शिवस्वामिने नमः,
ॐ गणस्वामिने नमः। ॐ सर्वस्वामिने नमः। ॐ सनातनाय नमः। ॐ अनन्तशक्तये नमः। ॐ अक्षोभ्याय नमः। ॐ पार्वतीप्रियनन्दनाय नमः। ॐ गङ्गासुताय नमः। ॐ शरोद्भूताय नमः। ॐ आहुताय नमः। ॐ पावकात्मजाय नमः। ॐ जृम्भाय नमः। ॐ प्रजृम्भाय नमः। ॐ उजृम्भाय नमः। ॐ कमलासनसंस्तुताय नमः। ॐ एकवर्णाय नमः। ॐ द्विवर्णाय नमः। ॐ त्रिवर्णाय नमः। ॐ सुमनोहराय नमः। ॐ चतुर्वर्णाय नमः। ॐ पञ्चवर्णाय नमः। ॐ प्रजापतये नमः। ॐ अहर्पतये नमः। ॐ अग्निगर्भाय नमः। ॐ सेमीगर्भाय नमः। ॐ विश्वरेतसे नमः। ॐ सुरारिघ्ने नमः। ॐ हरिद्वर्णाय नमः। ॐ शुभकराय नमः। ॐ वटवे नमः। ॐ वटुवेशभृते नमः। ॐ पूष्णे नमः। ॐ गभस्तये नमः। ॐ गहनाय नमः। ॐ चन्द्रवर्णाय नमः। ॐ कलाधराय नमः। ॐ मायाधराय नमः। ॐ महामायिने नमः। ॐ कैवल्याय नमः। ॐ शङ्करात्मजाय नमः। ॐ विश्वयोनये नमः। ॐ अमेयात्मने नमः। ॐ तेजोनिधये नमः। ॐ अनामयाय नमः। ॐ परमेष्ठिने नमः। ॐ परब्रह्मणे नमः। ॐ वेदगर्भाय नमः। ॐ विराट्सुताय नमः। ॐ पुलिन्दकन्याभर्त्रे नमः। ॐ महासारस्वतावृताय नमः। ॐ आश्रिताखिलदात्रे नमः। ॐ चोरघ्नाय नमः। ॐ रोगनाशनाय नमः। ॐ अनन्तमूर्तये नमः। ॐ आनन्दाय नमः। ॐ शिखण्डिकृतकेतनाय नमः। ॐ डम्भाय नमः। ॐ परमडम्भाय नमः। ॐ महाडम्भाय नमः। ॐ वृषाकपये नमः। ॐ कारणोपात्तदेहाय नमः। ॐ कारणातीतविग्रहाय नमः। ॐ अनीश्वराय नमः। ॐ अमृताय नमः। ॐ प्राणाय नमः। ॐ प्राणायामपरायणाय नमः। ॐ विरुद्धहन्त्रे नमः। ॐ वीरघ्नाय नमः। ॐ रक्तास्याय नमः। ॐ श्यामकन्धराय नमः। ॐ सुब्रह्मण्याय नमः। ॐ गुहाय नमः। ॐ प्रीताय नमः। ॐ ब्रह्मण्याय नमः। ॐ ब्राह्मणप्रियाय नमः। ॐ वंशवृद्धिकराय नमः। ॐ वेदवेद्याय नमः। ॐ अक्षयफलप्रदाय नमः। इति श्रीसुब्रह्मण्याष्टोत्तरशतनामावलिः। श्रीमद् रामायण अंतर्गत स्कंदोत्पत्ति। तप्यमाने तपो देवे देवासर्षिगणाः पुरा सेनापतिमभीप्सन्तः पितामहमुपागमन् ततो ब्रुवन् सुराः सर्वे भगवन्तं पितामहम् प्रणिपत्य शुभं वाक्यम् सेन्द्राः साग्निपुरोगमाः येन सेनापतिर्देव दत्तो भगवता पुरा तपः परममास्थाय तप्यते स्म सहो मया यदत्रानन्तरं कार्यं लोकानां हितकाम्यया संविधत्स्वविधानज्ञत्वं हि नः परमागतिः देवतानां वचः श्रुत्वा सर्वलोकपितामहः सान्त्वयन्मधुरैर्वाक्यैस्त्रिदशानिदमब्रवीत् शैलपुत्र्याय दुक्तं तन्न प्रजाः सन्तु पत्नीषु तस्या वचनमक्लिष्टं
सत्यमेव न संशयः। इयमाकाशगा गङ्गा यस्यां पुत्रं हुतासनः जनयिष्यति देवानां सेनापतिमरिन्दमम्। ज्येष्ठा शैलेन्द्रदुहिता मानयिष्यति तत्सुतम्। उमायास्तद्बहुमतं भविष्यति न संशयः। तच्छ्रुत्वा वचनं तस्य कृतार्था रघुनन्दन। प्रणिपत्य सुराः सर्वे पितामहमपूजयन्। ते गत्वा पर्वतं राम कैलासं धातुमण्डितम्। अग्निं नियोजयामासुः पुत्रार्धं सर्वदेवताः। देवकार्यमिदं देव संविधत्स्व हुतासन। शैलपुत्र्यां महातेजो गङ्गायां तेज उत्सृज। देवतानां प्रतिज्ञाय गङ्गामभ्येत्य पावकः। गर्भं धारय वै देवि देवतानामिदं प्रियम्। अग्नेस्तु वचनं श्रुत्वा दिव्यं रूपमधारयत्। दृष्ट्वा तन्महिमानां स समन्तादवकीर्यता। समन्ततस्तदा देवी मभ्यषिञ्चत पावकः। सर्वस्रोतांसि पूर्णानि गङ्गाया रघुनन्दन। तमुवाच ततो गङ्गा सर्वदेव पुरोगमम्। अशक्ता धारणे देव तव तेजः समुद्धतम्। दह्यमानाग्निना तेन सम्प्रव्यथितचेतना। अथाब्रवीदिदं गङ्गां सर्वदेवहुतासनः। इह हैमवते पादे गर्भोऽयं सन्निवेश्यताम्। श्रुत्वा त्वग्निवचो गङ्गा तं गर्भमतिभास्वरम्। उत्ससर्ज महातेजः स्रोतोभ्यो हि तदा नघा। यदस्या निर्गतं तस्मात् तप्तजाम्बूनदप्रभम्। काञ्चनं धरणीं प्राप्तं हिरण्यममलं शुभम्। ताम्रं कार्ष्णायसं चैव तैक्ष्णदेवाभ्यजायत। मलं तस्याभवत्तत्र त्रपुसीसकमेव च। तदेतद्धरणीं प्राप्य नानाधातुरवर्धत। निक्षिप्तमात्रे गर्भे तु तेजोभिरभिरञ्जितम्। सर्वं पर्वतसन्नद्धं सौवर्णमभवद्वनम्। जातरूपमिति ख्यातं तदा प्रभृतिराघव। सुवर्णं पुरुषव्याघ्र हुतासनसमप्रभम्। तृणवृक्षलतागुल्मं सर्वं भवति काञ्चनम्। तं कुमारं ततो जातं सेन्द्राः सह मरुद्गणाः। क्षीरसम्भावनार्थाय कृत्तिकाः समयोजयन्। ताः क्षीरं जातमात्रस्य कृत्वा समयमुत्तमम्। ददुः पुत्रोऽयमस्माकं सर्वासामिति निश्चिताः। ततस्तु देवताः सर्वाः कार्तिकेय इति ब्रुवन्। पुत्रस्त्रैलोक्यविख्यातो भविष्यति न संशयः। तेषां तद्वचनं श्रुत्वा स्कन्नं गर्भपरिस्रवे। स्नापयन् परया लक्ष्म्या दीप्यमानं यथानलम्। स्कन्दैत्यब्रुवन् देवाः स्कन्नं गर्भपरिस्रवात्। कार्तिकेयं महाभागं काकुत्सज्वलनोपनम्। प्रादुर्भूतं ततः क्षीरं कृत्तिकानामनुत्तमम्। षण्णां षडाननो भूत्वा जग्राहस्तनजं पयः। गृहीत्वा क्षीरमेकाह्ना सुकुमारवपुस्तदा। अजयत्स्वेन वीर्येण दैत्यसैन्यगणान् विभुः। सुरसेना गणपतिं ततस्तममलद्युतिम्। अभ्यषिञ्चन् सुरगणाः समेत्याग्निपुरोगमाः। एतशे रामगङ्गाया विस्तरोऽभिहितो मया।
कुमारसम्भवश्चैव धन्यः पुण्यस्तदैव च भक्तश्च यः कार्तिकेये काकुत्स्थभुवि मानवः आयुष्मान् पुत्रपौत्रैश्च स्कन्दसालोक्यतां व्रजेत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे कुमारोत्पत्तिर्नाम 37 सर्गः। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।